करं वन्दे स्वभक्तप्रियम् वन्दे लक्ष्मणसंयुतं रघुवरं भूपालचूडामणिं वन्दे ब्रह्मपरात्परं गुणमयं श्रेयस्करं शाश्वतम् यत्पादपङ्कजरजाश्रुतभिर्निमृग्यं यन्नाभिपङ्कजभवा मलासनश्च यन्नामसाररसिको भगवान् पुरारी रामचन्द्रमनिशं हृदि भावयामि रामचन्द्रमनिशं हृदि भावयामि। जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा शश्वदत्र हि दृश्यतां दिक्षुतावका विकृता सवस्त्वां विचिन्वते शरदद्वाशये साधुजात ससरसिजोदर श्रीमुषादृशा प्रतनाथ ते अशुल्कदाशिका परदनिघ्नतोने किं वद विसजलाप्ययाद्व्यालराक्षसात् वर्षमारुताद् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् विश्ववते वयं रक्षितामुः न खलु गोपिकानन्दनो भवान् अखिलदेहिनामन्तरात्मदिक् विघ्नसाधितो विश्वगुप्तये सखौ देयिवान् सात्वतां भुवि विरचिता वयं वृष्णिधूर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहम् व्रजजनार्तिहन् वीरयोषितां निजजनस्मय ध्वंसनस्मित भज सखे भवत्किङ्करीष्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनम् फणिफणार्पितं ते पदाम्बुजं कृणुकुचे सुना कृन्दिरक्षयम् मधुरया गिरा बल्गुवाक्यया बुधमनोज्ञया पुष्करे क्षण विदकरीरिमा वीरमुह्यतीरदर्शिधुना प्याययश्वना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम् श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रसितं प्रिया प्रेम वीक्षणं विहरणं च ते ध्यानमङ्गलम् रहसि संविदो या हृदि स्पृशा कुहकनो मना चोभयन्ति चलसि यत्रजाचार्यं पशूनलिनसुन्दरं नाथ ते पदं परीक्षये नीलकुन्तलै वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् स्मरं
अलग चीज है। प्रणत ये अलग है कामदं पद्मजार्चितं धरणिमण्डनं देयमापदे चरण पंकजं संतमं च ते रमणनस्तनेर्स्वर्पयादिहन् सुरत बरधनं शोकनाशनं स्वरित तो बोल रहा हूँ, आप देखिए उसमें आपको आवाज नहीं लगनी प्ले देख लीजिए बात करके। राग विस्मरणं नृणापितरवीरनस्ते कोई भी एक बात तो किसी से भी करिए ना। भवाननिकाननं त्रुटिर्युगायते उनको आवाज जाएगी, खोलेगा, बात तो करिए। श्रीमुखं च ते आप आगे बैठिए। सुतान् भया भ्रातृबान्धवान् तव योषिता तस्त्यजैन्निशि रहसि संविदं वीक्षयोदयं दिवसः सम्मान्यते पूज्यते भवन्तः सर्वेपि जानन्ति एव। अतः अस्मिन् दिने भवतां समेषां कृते अस्माकं शुभकामना। अहमस्मि इदानीम् अद्य संस्कृतगंगायां नैके कार्यक्रमाः प्रत्याह निदेशकाः सर्वज्ञ भूषणवर्याः अच्छा दिख नहीं रहे हैं। सम्यक् अयं दिवसः अनुष्ठितः महान् प्रमोदः वर्तते। अस्मिन् दिवसे संस्कृतस्य कृते विशिष्य संस्कृतशास्त्राणां कृते अस्माभिः किं करणीयं किं वा न करणीयम् एतादृशः संकल्पः अवश्यं विधेयः। तथापि सम्पूर्णं भारतम् अमुं दिवसं सम्यक् अनुसरति पालयति इति महत् प्रमोदस्थानम्। हो गया। गुरुजी बिल्कुल आ रहा है ना गुरुजी। किसी का भी नहीं, कोई जुड़ा है कि नहीं उसमें? वीडियो कोई नहीं शो करेगा अब तो। गुरुजी आवाज आ रही है, आवाज ठीक से नहीं आ रही है गुरु जी की। लेट होगा तो आपकी वीडियो चल रही है, आ रही है ना? चलिए ठीक है, चलते हैं। आज फेसबुक से सुन लेंगे। गुरु जी की आवाज ठीक से नहीं आ रही है जूम पे। अच्छा है, आप भी सुनिए सर्वज्ञ जी। इतः प्रागस्माभिः अभिधानं च प्रायेण तींकृत तद्धित समासैः एतत् सर्वम् अधीतम्। अत्र एकः नूतनः विषयः इदानीम् आरभ्यते। यथा भट्टोजीदीक्षितेन उक्तमासीत् अभिधानं च प्रायेण तींकृत तद्धित समासैः। भाष्यकृता अत्र परिगणने प्रायेण इति पदं न दत्तम्, किन्तु सर्वादौ वामनेन प्रायेण इति पदं दत्तं वर्तते। एवञ्च स्वरूपम् इदानीं भवति अभिधानं च प्रायेण किंकृत तद्धित समासैः। यदा उच्यते अयं देवदत्तः प्रायेण विद्यालयं गच्छति, प्रायेण इत्यस्य सर्वदा इत्यर्थो न भवति। प्रायेण इत्यस्य आधिक्येन प्राचुर्येण अयं विद्यालयं गच्छति। आधिक्येन इति उच्यमाने यदा कदा विद्यालयं न गच्छति इत्यर्थः प्रतीयते। तद्वदेव कर्माधिकारकाणाम् अभिधानं किंकृत तद्धित समासैः प्रायेण भवति, अर्थात आधिक्येन भवति, अर्थात सर्वदा एभिरेव अभिधानम् इति न अन्येनापि अभिधानं भवति इति ज्ञायते। तत्र तिङा अभिधानस्य उदाहरणं हरिः सेव्यते, कृता अभिधानस्य उदाहरणं लक्ष्म्या सेवितः, तद्धितेन अभिधानस्य उदाहरणम् अस्माभिः तत्र दृष्टमस्ति। किं दृष्टं? यथा सत्यः अश्वः इत्यादौ समासेन अभिधानं
प्राप्तानन्दः इत्यत्र अभिधानम् अस्माभिः दृष्टम्। एवञ्च चतुर्णाम् उदाहरणानि भट्टोजिदीक्षितेन पूर्वं दत्तानि सन्ति। इदानीम् अस्मिन् वाक्ये प्रायेण इति यत् पदं प्रोक्तं तस्य फलं वक्तुम् इच्छति, फलं वक्तुं यतते। अर्थात् प्रायेण यदि अभिधानं क्वचित् क्वचित् अन्येनापि अभिधानं भवति तर्हि केन अभिधानम् इति जिज्ञासा जायते। अतः उक्तं क्वचित् निपातेनाप्यभिधानम्। अर्थात् कर्माधिकारकाणां क्वचित् क्वचित् निपातेनाप्यभिधानं जायते। उदाहरणम् इदानीं वक्ति यथा बीसवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम्। इदं वाक्यं कुमारसम्भव काव्यस्य द्वितीय सर्गस्य अंशभूतं वर्तते। इदं वाक्यं तावत् ब्रह्मणः मुखात् उक्तं वर्तते। ब्रह्मा तावत् देवगणान् अधिकृत्य तारकासुर विषये वदति। किं वदति? बीसवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम्। तत्र प्रसंगः वर्तते, देवगुरुणा देवा आदिष्टाः भवन्तः सर्वेऽपि तत्र ब्रह्मणः सकाशे गच्छन्तु, तारकासुरस्य वधस्य उपायं पृच्छन्तु। तदा सर्वे देवा ब्रह्माण्डं प्रति गतवन्तः। तत्र गत्वा तैः उक्तं तस्य नाशः कथं भवेत्, भवान् एव नाशं करोतु। तदा ब्रह्मा तान् देवान् प्रतिवक्ति। सम्पूर्णं पद्यम् इत्थं वर्तते, इतः स दैत्यः प्राप्तश्रीर्नेत एवार्हति क्षयं बीसवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम्। अर्थात् इतः स दैत्यः प्राप्तश्रीः येन सह प्राप्तश्रीः दैत्यः इतः। अर्थात् अस्मादेव ऐश्वर्यं तेन लब्धमस्ति, अस्माभिरेव तादृशं वरदानं दत्तमस्ति। अतः इतः तस्य क्षयं भवितुं नार्हति, तस्य नाशम् अहं न करोमि इति ब्रह्मा तान् प्रतिवदति। तत्र कारणं ददाति ब्रह्मा। किं कारणं? बीसवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम्। वर्तते तत्र कश्चन शिवस्य अंशः सेना कुमारसम्भव काव्यादागतम्। अत्र इदानीं पश्यामः, बीसवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम्। इदानीं यदि केवलं तिङा अभिधानमुच्यते, कृताभिधानमुच्यते, तद्धितेन अभिधानमुच्यते, समासेन अभिधानमुच्यते, निपातेन अभिधानं नोच्यते, तदा बीसवृक्षम् अपि इत्यत्र द्वितीयया भाव्यं न तु प्रथमया भाव्यम्। कविना अत्र प्रथमायाः प्रयोगः कृतः। प्रथमायाः साधुत्वं कथं भवेत् इति चिन्ता इदानीं प्रवर्तते। एतावता वामनः, भट्टोजिदीक्षितः इमे सर्वे प्राचीनाः वैयाकरणाः निपातेनापि कर्माधिकारकाणाम् अभिधानं वदन्ति। तर्हि अत्र प्रकृते निपातद्वयं वर्तते। एकस्तावत् निपातः अपि शब्दः, द्वितीयस्तावत् निपातः असाम्प्रतम् इत्यत्र विद्यमानः साम्प्रतम् इति शब्दः।
केन अभिधानं तदात्र उच्यते असाम्प्रतं घटकेन साम्प्रतमिति निपातेन अत्र कर्मणः अभिधानमस्ति। अन्यथा पश्यतु बीजवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम् इति वाक्ये क्रियापदद्वयं वर्तते। एकञ्च क्रियापदं छेतुमिति, द्वितीयञ्च क्रियापदं संवर्ध्य इति। संवर्ध्य इत्यत्र अक्त्वा प्रत्ययः, छेतुम् इत्यत्र तुम् प्रत्ययः। गतदिने अस्माभिः सर्वैः अधीतमेव इदम् अधीतम् अव्ययकृतः भावे विधानम्। अव्यय संज्ञा प्रयोजकाः अक्त्वादि प्रत्ययाः कृत प्रत्ययाः भावे भवन्ति। एवञ्च संवर्ध्य इत्यत्र छेतुम् इत्यत्र यस्तावत् त्वा प्रत्ययः यस्तावत् तुन् प्रत्ययः इमौ द्वौ अपि भावे वर्तेते। भावस्य विधानम्। अतः संवर्धन क्रिया निरूपितं कर्मत्वं छेदन क्रिया निरूपितं वा कर्मत्वं वृक्षगतम् इदानीम् अनुक्तम् अनभिहितं वर्तते। अनुक्तत्वात् अत्र द्वितीयया भाव्यं कविना तावत् प्रथमा कृता। प्रथमायाः साधुत्वं तदा एव संभवति यदा अस्माभिः निपातेनापि अभिधानम् अंगीक्रियते। यदा निपातेन अभिधानम् अंगीक्रियते तदा असाम्प्रतं घटकीभूतः यस्तावत् साम्प्रत शब्दः तेन शब्देन कर्मकारकम् अत्र उक्तं भवति। उक्तत्वात् प्राक्तदिकार्थमात्रे प्रथमा, अतएव बीजवृक्षः इत्यत्र प्रथमा जायते, द्वितीया न भवति। कथम् अत्र समन्वयमपि किञ्चिदहं वदामि। पश्यतु, असाम्प्रतम् इत्यस्य विवरणं दीक्षितेन कृतं न युज्यते। पश्यतु, असाम्प्रतम् इत्यत्र अ इत्यस्य विवरणं न इति, साम्प्रतम् इत्यस्य विवरणं युज्यते इति। तर्हि विवरणवाक्यं यदा भवति बीजवृक्षोऽपि संवर्ध्य छेतुं न युज्यते, न युज्यते इत्यत्र ते प्रत्ययः कर्मणि तिङा कर्मणः अभिधानमस्ति, तदा तत्र प्रथमा जायते। इदानीं न युज्यते इत्यस्य स्थाने असाम्प्रतम् इति प्रयुक्तमस्ति। अत्र तिङपि नास्ति, कृत् प्रत्ययोऽपि नास्ति, तद्धितः अपि नास्ति, समासोऽपि नास्ति। इदानीं केन अभिधानं कर्मणः स्यादिति चिन्ता। तदा अत्र उच्यते साम्प्रत शब्दः निपातः, तेन निपातेन अत्र कर्मणः अभिधानम्, अतएव अत्र द्वितीया भवति इति प्राचीनाः वदन्ति। एका अपरापि चिन्ता पाणिनीय प्रदीप नामके ग्रन्थे अस्माभिः दृष्टा। तां चिन्ताम् अहं श्रावयामि। तत्र ते उक्तवन्तः भो अत्र निपातद्वयं वर्तते। अपि शब्दः साम्प्रत शब्दश्च, अनयोः द्वयोः निपातयोर्मध्ये केन कर्मणः अभिधानम् इति कथं भवता निश्चयः विधीयते। यथा तत्र साम्प्रत शब्देन अभिधानं तद्वत् अपि शब्देनापि अभिधानं वक्तुं शक्यते। तदा तत्र उक्तवन्तः अपि शब्देन कर्मणः अभिधानं क्वापि न दृष्टम्। यदि अपि शब्देनापि कर्मणः अभिधानं स्यात् तदा चैत्रः ग्रामम् अपि गच्छति। अत्र ग्रामम् अपि इत्यत्रापि द्वितीया न स्यात्, अपि न उक्तत्वात् कर्मणः, किन्तु अपि घटते
आप देख यार, देख रहे थे ना जी। हम्म। अब आ रहा है अब सही आ रहा है। हाँ ठीक है, वो आज नहीं छोड़ दीजिए वैसे। हाँ, एवंच अत्र 20 वृक्षोपि संवर्ध्य स्वयं छेतुम असाम्प्रतम इति पद्यांसे अपि शब्देन कर्मणः अध्यानं नांगीक्रियते अपितु तत्र असाम्प्रतम इत्यत्र विद्यमानेन साम्प्रत शब्देन अत्र कर्मणः अभिधानम् उच्यते। अत्रापि छात्राः यदा कदा भ्रान्ताः भवन्ति, ते वदन्ति असाम्प्रतम इत्यनेन अभिधानं नास्ति, साम्प्रत घटकेन साम्प्रत इति निपातेन कर्मणः अभिधानम् एवं यत् पदं दत्तं तेन पदेन इदं ज्ञायते क्वचित् तत्र निपातेनापि अभिधानं जायते। अन्यान्यपि उदाहरणानि प्राप्यन्ते, यथा माघ काव्ये नारद इत्यबोधि सः कृष्णः नारद इति अबोधि। अत्रापि नारदम इति भवेत्, कर्मणि द्वितीया भवेत्, किन्तु इति शब्दः कर्मकारकं ब्रूते। इति शब्देन निपातेन कर्मणः उक्तत्वात् तत्र कर्मवाचकात् नारद प्रातिपदिकात् प्रथमा एव जायते इति प्राचीनाः वैयाकरणाः भट्टोजी दीक्षित प्रभृतयः वदन्ति। अत्र तदेव अत्र वदति, पूर्वं ग्रन्थं पठामः अनन्तरं खण्डनं पठामः। अत्यन्तं रुचिकरः अयं विषयः, लोकोपकारी अयं विषयः। तदेव वदति यदुक्तं प्रायेण इति तस्य फलम् आह क्वचिदिति। अर्थात तत्र अभिधानं च प्रायेण किंकृत तद्धित समासैः इत्यत्र प्रायेण इति यदुक्तं तस्य फलं वर्तते क्वचित् क्वचित् निपातेनाप्यभिधानं जायते। अतएव तत्र कालिदास प्रणीते काव्ये 20 वृक्षोपि संवर्ध्य स्वयं छेतुम असाम्प्रतम इत्यत्र कर्मणः उक्तत्वात् कर्मणि प्रथमा विभक्तिर्जायते। तदेव अग्रे वदति कथम अत्र द्वितीया प्राप्ता 20 वृक्षः इति। यदि तु वर्धिच्छिद्योर अन्यतरेण सह कर्मतया अन्वयो विवक्षते तदा द्वितीया स्यादेवेति ध्येयम्। इदानीम् उच्यते तत्र तत्र किमस्ति, अत्र वर्धि छिदि क्रिया वर्तते, अन्यतरेण सह कर्मतया अन्वय विवक्षायां तु द्वितीया स्यादेव, द्वितीया वेदेव। अतः अत्र निपातेन अभिधानम् उच्यते प्राचीनैः। अत्र एकः विषयः पूर्वम् उच्यते, अनन्तरं ग्रन्थं पठामः यत्र अस्माकं सर्वेषाम् उपयोगिता अस्ति। यथा मया प्रतिपादितं प्राचीनैस्तावत् किं क्रियते, अत्र निपातेन अभिधानम् उच्यते, किन्तु नव्याः वदन्ति निपातेन अभिधान स्वीकारे मानं नास्ति, प्रमाणं नास्ति। तर्हि इदानीं प्रश्नः भवति, यदि निपातेन अभिधानं नाङ्गीक्रियते तदा 20 वृक्षोपि इत्यत्र कथं प्रथमा इति जिज्ञासा जायते। तस्यां जिज्ञासायां सत्यां नागेशः वदति, भो अत्र छेतुम् इत्यत्र तुमुन् प्रत्ययः वर्तते, तुमुन् प्रत्यय केन क्रियते भवता इति प्रश्नः। तत्र मुख्यं सूत्रमस्ति तुमुन् रबुलौ
क्रियायां क्रियार्थायां। अस्य अर्थः भवता ज्ञायते। क्रियार्थायां क्रियायां सत्यां। क्रियार्था क्रिया इत्यस्य अर्थः भवति क्रिया फलिका क्रिया यदा भवति। एकस्याः क्रियायाः अपरा क्रिया यदा फलं भवति तादृश क्रिया बोधकं पदं यदि उपपदं तदा तुमुन् प्रत्ययः। अस्य उदाहरणं भोक्तुं याति। भोक्तुं याति इत्यत्र पश्यतु, एका क्रिया भुजि क्रिया, अपरा क्रिया गमन क्रिया, अतः फलात्मिका क्रिया भुजि क्रिया वर्तते। भुजि क्रिया तावत् फलं गमन क्रियायाः फलं वर्तते। एवंच क्रिया अर्थः फलं यस्याः क्रियायाः तादृशी क्रिया भवति गमन क्रिया, तदवाचकं पदं याति पदं तद उपपदं चेत् तदा तत्र फलात्मिका या क्रिया तदवाचकात् धातोः तुमुन् प्रत्ययः भवति। प्रकृते तादृशी काचित् क्रिया नास्ति। क्रियार्था अन्या क्रिया अत्र नैव प्रयुक्ता, अतः तेन सूत्रेण अत्र तुमुन् प्रत्ययः वक्तुं न शक्यते। अतः तुमुन् णवुलौ क्रियायां क्रियार्थायां इति सूत्रेण यथा भोक्तुं याति इत्यत्र तुमुन् प्रत्ययः तदवत् विषवृक्षोऽपि संवर्ध्य छेतुम् असाम्प्रतम् इत्यत्र तुमुन् प्रत्ययः भवितुं नार्हति। इदानीम् अपरम् एकं सूत्रमस्ति तुमुन् विधायकं। किं सूत्रं? तत्र बृहत् सूत्रं वर्तते। सक धृस ज्ञा ग्ला इत्यादि सूत्रमस्ति। तेन सूत्रेण एभ्यः धातुभ्यः तत्र एतेषां यदा प्रयोगः भवति एतदर्थकाः धातवः यदा भवन्ति एतेषु उपपदेषु तुमुन् प्रत्ययः विधीयते। तादृशः अपि धातुः अत्र परिगणिताः ये धातवः तेषां मध्ये यः कश्चनपि धातुः लिखितः स धातुः प्रकृते नास्ति। अतः तेनापि सूत्रेण अत्र तुमुन् प्रत्ययः वक्तुं न शक्यते। अवशिष्टम् इदानीं सूत्रं भवति समान कर्तृक। तत्र अवशिष्टं सूत्रमस्ति समान कर्तृकेषु तुमुन्। समान कर्तृकेषु तुमुन् एकं सूत्रं वर्तते। तत्र इच्छार्थकेषु इति अनुवर्तते। एवञ्च अर्थः भवति समान कर्तृकेषु इच्छार्थकेषु तत्र तुमुन् प्रत्ययः। अतः छेतुम् इत्यत्र तुमुनः साधुत्वाय अस्माभिः इच्छार्थकः धातुः कश्चन आनेयः। एवञ्च इष्यते इति क्रियापदम् अत्र अध्याह्रियते। इष्यते इति क्रियापदं यदा आगच्छति तदा अत्र इच्छार्थकः इस धातु इदानीं प्रयुक्तः। तत्र इच्छार्थकं पदं वर्तते इष्यते इति पदम्। अर्थात् एवं वक्तुं शक्यते इच्छार्थकः धातुः इस धातुः तद घटितं पदम् इष्यते इति पदं तस्मिन् सति अत्र तुमुन् प्रत्ययः भवितुम् अर्हति। एवञ्च छेतुम् इत्यत्र समान कर्तृकेषु तुमुन् इत्यनेनैव तुमुन् प्रत्ययः वक्तव्यः। तस्य कृते इष्यते इति पदस्य अध्याहारः वक्तव्यः। यदा इष्यते इति पदम् आगतं तदा तु इष्यते इत्यत्र ते प्रत्ययः वर्तते तिङ् प्रत्ययः। तेनैव तिङ् प्रत्ययेन इदानीं कर्मणः अभिधानं कर्मणः उक्तत्वात् अत्र प्रात्पदिकार्थलिङ्ग परिमाण वचन मात्रे प्रथमा इति सूत्रेण प्रात्पदिकार्थे प्रथमा भवति। अतः निपातेन अभिधानस्य अत्र फलं भवितुं नार्हति। एवञ्च अत्र अर्थः भवति विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् इष्यते यत् तद असाम्प्रतम्। अर्थात् विषवृक्षः सम्यक् वर्धयित्वा स्वयं छेतुम् इष्यते स विषवृक्षः तद अयुक्तम् असाम्प्रतम्। अर्थात् इच्छा अयुक्ता। यद्यपि इच्छायाः अयुक्तत्वं नास्ति,
अपितु इच्छा विषयस्य छेदनस्य अयुक्तत्वम्। अतः विषये अयुक्तता इच्छायां विषयिण्याम् आरोप्यते। अतः उक्तम् तत्र 20 वृक्षोपि संवर्ध्य स्वयं छेतुम् इष्यते यत् तद असाम्प्रतम्। वस्तुतः इच्छा विषयस्य छेदनस्य अयुक्तत्वम् अनेन वाक्येन कविना प्रतिपादितं ब्रह्ममुखात्। यतः तारकासुरः तेन तस्य आशीर्वादेन वर्धितः। अतः यदि सः 20 वृक्षः, 20 वृक्षः अत्र षष्ठी तत्पुरुषः, तस्य पूर्वं संवर्धनं कृतम् अनन्तरं स्वयमेव छेदनम् अयुक्तं भवति इति अत्र प्रतिपादितं वर्तते। एवञ्च छेतुमित्यत्र तुमुनः साधुत्वाय इष्यते इति क्रियापदम् अवश्यम् आनेयम्। तत्र इष्यते इत्यत्र ते प्रत्ययेन तिङा कर्मणः उक्तत्वात् तत्र तिङा अभिधानं न तु निपातेन अभिधानम्। अतएव भगवता इदं परिगणनं कृतं न तु उदाहरणम्। अत्र प्राचीनाः वैयाकरणाः वदन्ति अभिधानञ्च प्रायेण तिङ्कृत् तद्धित समासैः इति तु उदाहरणमात्रं न तु परिगणनम्। किन्तु भट्टोजी दीक्षित प्रभृतयः अत्र वदन्ति नेदम् उदाहरणम् इदं परिगणनम्। एतावता प्रायेण इति पदं यत् वामनेन पूर्वं दत्तम् अनन्तरं दीक्षित प्रभृतयः इदम् उक्तवन्तः प्रायेण इति तत्सर्वं भाष्य विरुद्धम्। अत्र एकम् उदाहरणम् आगच्छति। किम् उदाहरणं? यथा अमुम नारद इति अबोधिसः इति वाक्यस्य कथं साधुत्वम्? अत्र पश्यन्तु, इदं वाक्यं वर्तते माघकाव्यस्य शिशुपालवधस्य संपूर्णं पद्यमस्ति। एवं चयस्त्विषाम् इत्यवधारितं पुरा ततः शरीरीति विभाविता कृतिं विभक्तावयवं पुमानिति क्रमाद अमुम नारदित्यबोधिसः। अत्र अबोधि अत्र लुङ् लकारः ति चिण् चिणो लुक् इत्यनेन प्रत्ययस्य लुक् जातः। किन्तु अत्र लुङ् तावत् कर्मणि नास्ति, अपितु कर्तरि वर्तते। विशेष सूत्रेण दीपजन बुध इति सूत्रेण कर्तरि वर्तते चिण्। एवञ्चत्र सः विभु कृष्णः अबोधि। कम अमुम अबोधि? अमुम अबोधि अर्थात नारदम अबोधि। एवं व्याख्यानं प्राचीनाः कुर्वन्ति। अर्थात पूर्वं किम् अवगतं? त्विषां चयः तेजसां पुञ्जः, अनन्तरम् आकृतिः दृष्टा, तेन शरीरी एवं ज्ञानं जातम्। अनन्तरं तत्र अवयवाः दृष्टाः, तदा अयं पुमान् इति ज्ञानम्। अनन्तरम् अमुम् आगच्छन्तं पुरुषं नारदः इत्यबोधिसः। एवं तत्र वर्णनं वर्तते। अर्थात् पूर्वं तेज पुंज रूपेण ज्ञानं, सामान्य ज्ञानं, पुनः विशेष ज्ञानं शरीरी इति ज्ञानं, ततोपि विशेष ज्ञानं तत्र पुरुषः इति ज्ञानं, अनन्तरं विशेष ज्ञानं जातं नारदः। आगच्छन्तम् अमुम् नारदित्यबोधिसः कृष्णः। एवं रूपेण तत्र काव्यं वर्तते। भवेन्नाम अस्माकं प्रयोजनं तावदेव अमुम् नारद इत्यबोधिसः। नारदः इत्यत्र कथं प्रथमः? यतो हि अत्र वर्तते अमुम् नारदम् इति शब्दं न योजयामः, तदा एवं वक्तुं शक्यते अमुम् आगच्छन्तं पुरुषं नारदम् अबोधि स कृष्णः। अर्थात कृष्णः विभुः, सः प्रसंगः कश्चन वर्तते कृष्णस्य। अत्र प्राचीनाः वदन्ति, पश्यतु, यदा अम् विभक्ति वर्तते तदा इति शब्दस्य आवश्यकता नास्ति। सामान्य भाषया अहम् इदानीं वदामि, यदा
तस्य स्थाने इति शब्दः वर्तते। इति शब्दः कर्म कारकं यदा ब्रूते तदा इति शब्देन निपातेन कर्मणः उक्तत्वात् तत्र प्रातिपदिकार्थ मात्रे प्रथमा भवति। अतएव नारद इति उच्यते। यदा इति शब्दः न प्रयुज्यते तदा अबोधि इत्यत्र लकारः कर्तरि वर्तते, तेन कर्तुः उक्तत्वात् विभुः सः इत्यत्र कर्तरि प्रथमा, नारदम इत्यत्र द्वितीया एव भवति। किन्तु अम इत्यस्य स्थाने कर्म कारकं वक्तुं यदा कविना माघेन इति शब्दः प्रयुक्तः तदा द्वितीयायाः प्रयोगः न भवति। इति शब्देन कर्मणः उक्तत्वात् इदानीं तत्र प्रथमा विभक्ति प्रातिपदिकार्थ मात्रे जाता। एवंच तत्र अमुम आगच्छन्तं पुरुषं नारदम अबोधिसः एवं रूपेण अस्य वाक्यस्य साधुता भवति प्राचीनानां मते। नव्याः वदन्ति भो एवं नास्ति। अत्र वस्तुतः नारदः इति कर्म कारकमेव नास्ति। कर्म कारकं तावत् अमुम अदस पदार्थः कर्म कारकम् अस्ति, कर्म संज्ञकः अस्ति। नारदः इति तु ज्ञानस्य स्वरूपम् अर्थात धात्वर्थ फलम यद ज्ञानम् अस्ति तद ज्ञानं कीदृशं तत्र अभेदेन अन्वितं नारदः इति स्वरूपम्। पश्यन्तु भवन्तः, अत्र बुध धात्वर्थः ज्ञानानुकूलः व्यापारः। तत्र ज्ञानं सामान्यं, किन्तु इदानीं ज्ञानं कीदृशं तत्र अभेदेन विशेषणं नारदः इति। नारदः इत्याकारकं ज्ञानम्, अर्थात नारदः इति धात्वर्थ फलम न तु फलाश्रयः। अत्र फलाश्रयस्तावत् अदस् पदार्थः। अमुम अत्र पश्यतु कथम अन्वयः भवति। तत्र आगच्छन्तं पुरुषं पुरुष विषये नारदः इत्याकारकं ज्ञानम्, अर्थात बुध धात्वर्थः यह व्यापारः तादृश व्यापार जन्यं फलमस्ति ज्ञानम्। तच्च ज्ञानं कीदृशं कथम रूपं तदा उच्यते नारदः इति रूपम्। तादृशस्य ज्ञानस्य आश्रयः अदस् पदार्थः, फलाश्रयः। नारदः इति तु ज्ञानस्वरूपं फलस्वरूपं न तु फलाश्रयः। एतावता तत्र फलाश्रयस्य अदस् पदार्थस्य कर्मत्वेपि नारदः इत्यस्य कर्मत्वमेव नास्ति, अपितु फलत्वमस्ति, न तु फलाश्रयत्वम्। एतावता अत्र कर्म संज्ञा नास्ति। कर्म संज्ञा नास्ति तदा द्वितीया न भवति, अत्र प्रथमा एव भवति। किन्तु अत्र एका जिज्ञासा भवति भवेन्नाम, कृष्णस्य यद् ज्ञानं जातं तस्य ज्ञानस्य अभिलापः नारदः इति प्रथमान्तेन पदेन क्रियते। अर्थात नारदः इत्याकारकं ज्ञानं जातं, तच्च तत्र प्रथमान्तमस्ति इति सत्यं। फलाश्रयः नास्ति, अपितु ज्ञान रूपमेव फल रूपमेव। किन्तु अस्तोकं पचत इत्यत्र यथा फलमपि फलाश्रयः भवति। पचत इत्यत्र पच धात्वर्थः विक्लित्यनुकूलो व्यापारः। तर्हि विक्लित्याश्रयस्य तण्डुलस्य यथा कर्म संज्ञा भवति तद्वाचका द्वितीया यथा भवति, तथैव विक्लित्तिरपि व्यपदेशीवद् भावेन विक्लित्याश्रयः, अर्थात फलमपि फलाश्रयः, फलस्यापि कर्म संज्ञा भवति। अतः तत्र अभेदेन अन्वितं यद्यद् भवति तत्र द्वितीया भवति। शोभनं पचति अस्तोकं पचति। तद्वदेव नारदः इत्याकारकं ज्ञानं जातं। ज्ञानं तावत् फलम्, ज्ञानस्वरूपम् अस्ति नारदः, तर्हि फलमपि फलाश्रयः। अतः नारदः इत्यस्यापि कर्म संज्ञा त्वस्तेव, फलस्यापि फलाश्रयत्वादितृत्या। अतः पुनरपि अत्र द्वितीया भाव्यं। कथम अत्र द्वितीया न भवति तदा उच्यते
अत्र यत् फलमस्ति नारदः इत्याकारकं प्रथमान्तं प्रथमान्तेन शब्देन अभिलप्यमानं ज्ञानं तावत् फलम्। अतः तदुपस्थापकं वर्तते ज्ञानः इति पदं प्रथमान्तं तच्च नैव प्रातिपदिकम्। अप्रातिपदिकत्वात् तत्र द्वितीया न प्रवर्तते इति नव्याः अत्र वदन्ति। पश्यन्तु अत्र विषयद्वयं वर्तते। नारदः इति इत्याकारकं ज्ञानं फलं न तु फलाश्रयः, तस्य कर्म संज्ञा नास्ति। फलस्यापि फलाश्रयत्वम् उक्त्वा यदि कर्म संज्ञा उच्यते अथापि अत्र द्वितीया न भवति। तत्र कर्मोपस्थापकम् अर्थात फलोपस्थापकं नारदः इति प्रथमान्तं स्वरूपं तस्य अप्रातिपदिकत्वात् द्वितीया विभक्तिर्न भवति इति नव्याः वदन्ति। एतावता इति शब्देन अभिधानस्य तत्र आवश्यकता नास्ति। एवञ्च अत्र शाब्दबोधः भवति। अदस पदार्थ कर्मकं कृष्णनिष्ठ कर्मकः कृष्णनिष्ठः नारदः इत्याकारक ज्ञानानुकूलः अतीतकालिकः व्यापारः। एवं प्रकारेण अत्र बोधः अंगीकृतः। अर्थात बुद्ध धात्वर्थः ज्ञानं फलं तत्र अभेदान्वयी नारदः इति। अर्थात ज्ञानस्य स्वरूप बोधकम् इदं पदं प्रथमान्तं एतावता तस्य कर्म संज्ञा एव नास्ति, फलाश्रयत्वं नास्ति, एतावता द्वितीया न भवति। ज्ञानस्यापि ज्ञानाश्रयत्वं फलस्यापि फलाश्रयत्वम् इत्युक्त्वा कर्म संज्ञायाम् अपि द्वितीया न भवति। कुतः? तत्र प्रथमान्तस्य अप्रातिपदिकत्वात् एवं रूपेण व्याख्यानं वर्तते। एवञ्च इति शब्देन अन्येन निपातेन वा यत्र यत्र प्राचीनैः अभिधानमुक्तं तस्य अभिधानस्य नव्याः प्रकारान्तरेण खण्डनं कुर्वन्ति। एतावता अभिधानञ्च तिङ्कृत तद्धित समासैः यद भगवता भाष्यकृता भाष्ये प्रोक्तं तत् परिगणनं न तावत् उदाहरणमात्रम्। एतावता प्रायण इति पदम् अत्र न देयम्। अन्यदपि तत्र एकम् अत्र टिप्पणी दत्ता वर्तते। तां टिप्पणीमपि भवतां कृते अहं श्रावयामि। परे तु निपातेन अभिधानस्य कारक विभक्ति प्रयोजकत्वेन फलम्। 20 वृक्षः इत्यत्र तु छेतुम् इत्यत्र तुमुनः साधुत्वाय क्रियाध्यारः आवश्यकः यथा मया प्रोक्तम्। छेतुम् इत्यत्र तुमुनः साधुत्वाय अत्र इच्छार्थकः धातु आनेयः, इष्यते इति पदम् आनेयम्, तत्र तिङा एव अभिधानम्। एतावता अत्र निपातेन अभिधानस्य आवश्यकता नास्ति। पुनः तथा च 20 वृक्षोऽपि संवर्ध्य स्वयं छेतुम् इष्यते यत् तद् असाम्प्रतम् इत्यर्थेन अध्याहृत तिङा कर्मणः एव उक्तत्वात् न द्वितीया। अग्रिमं बहु सम्यक् अत्र दत्तमस्ति। यथा मया प्रोक्तं नारदित्यबोधिसः इत्यत्र अबोधि इत्यस्य अमुम् इत्येव कर्म, अर्थात अबोधि इति क्रियापदं यत् वर्तते तस्य क्रियापदस्य अमुम् इति कर्म वर्तते, न तु नारदः इति। कथं? नारदः इति ज्ञानस्य स्वरूपं न तु फलाश्रयः। अन्वयः कथमस्ति? अमुम् आगच्छन्तं पदार्थम अबोधि इत्यनेन अदः पदार्थनिष्ठ विषयता निरूपक अतीतकालिक हरिनिष्ठ ज्ञानानुकूलो व्यापारः इति बोधः। ज्ञायते भवद्भिः। तत्र आगच्छन्तः आगच्छन्तम् अमुं पुरुषम् अबोधि, तत्र अदस् पदार्थः कर्मकारकम्। अतः अदस् पदार्थनिष्ठ विषयता निरूपकं यद ज्ञानं तादृश ज्ञान जनकः हरिनिष्ठः कृष्णनिष्ठः अतीतकालिकः भूतकालिकः व्यापारः इति अन्वयः। एवञ्च अत्र धात्वर्थः यः फलं यत् फलं ज्ञान रूपं तादृशस्य ज्ञान रूपस्य फलस्य आश्रयः अत्र वर्तते अदस् पदार्थः।
तस्य कर्म संज्ञायां तस्य अनुक्तत्वात् तदवाचकात् द्वितीयायां सत्यां अमुम अबोधिसः अमुम इति रूपम्। इदानीं तत्र कृष्णस्य यद् ज्ञानं तद् ज्ञानं कीदृशं तदा वदति नारद इति ज्ञानम्। अर्थात फलस्य स्वरूपमिदं न तु फलस्य आश्रयः। फलाश्रयः नास्ति तदा कर्म संज्ञा नास्ति, अतएव द्वितीया नास्ति इति पूर्वम् उक्तम्। अनन्तरं पूर्वपक्षिणा उक्तं भो ज्ञानं यदि फलं तत्स्वरूपं नारदः इति तदा फलमपि फलाश्रयः पुनरपि कर्म संज्ञा यथा स्तोकं पचति इत्यत्र भवति तदा उच्यते यद्यपि तथा कर्मत्वमस्ति किन्तु तदुपस्थापकं प्रातिपदिकं नास्ति, अपितु ज्ञानस्वरूपमस्ति नारदः इत्याकारकम्। प्रथमान्तेन पदेन अभिलप्यमानं तज् ज्ञानं तस्य प्रथमान्तस्य अप्रातिपदिकत्वात् तत्र द्वितीया वक्तुं न शक्यते। तदेव अत्र उक्तम् इति बोधः। तत्र ज्ञानाकाराकाङ्क्षायां नारदः इति ज्ञानाकार निर्देशः ननु नारदः इत्यस्य अभेदेन ज्ञानान्वये फलस्यापि फलाश्रयत्वात् कर्मतया द्वितीया दुर्वारा इति चेन्न नारदः इति प्रथमान्तस्यैव ज्ञानाकारत्वेन अप्रातिपदिकत्वात् तदप्राप्तेः। अस्य एतावत् पर्यन्तं यद् मया उक्तं तस्य अपरमपि फलमस्ति। निपातेन अभिधानम् अङ्गीक्रियते तदा अधिहरि इत्यत्र दोषः। काचित् विशिष्टा कल्पना कर्तव्या भवति। पश्यतु दीक्षितः भट्टोजी दीक्षितः तत्र वदति तत्र अलौकिकं विग्रहवाक्यं तत्र दत्तं वर्तते हरि ङी अधि। तत्र अयं प्रश्नः भवति भो तत्र ङी विभक्तेः प्रतिपाद्यं यद् अधिकरणत्वं तद् अधिकरणत्वम् इदानीम् अधिना प्रोच्यते। तर्हि अधि इति निपातेनैव अधिकरणस्य अभिधानात् अत्र सप्तमी न स्यात्। यथा नारदित्यबोधिसः 20 वृक्षोपि इत्यादिषु स्थलेषु निपातेन कर्मणः उक्तत्वात् द्वितीया भवता नाङ्गीक्रियते, तदवत् अधिशब्देन यदि अधिकरणत्वस्य विधानं तदा ङी विभक्तेः कथं प्रयोगः? तदा तत्र उच्यते प्राचीनैः वैयाकरणैः वचन सामर्थ्यात्। वचन सामर्थ्यम् इत्यस्य को अभिप्रायः तदा भवद्भिः ज्ञायते एव। तत्र विभक्त्यर्थादिषु वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते, न तु प्रातिपदिकेन सह समस्यते। इदानीं सुबन्तेन यदि समासः ङी विभक्तेः यदा प्रयोगः नास्ति तदा अत्र समासः एव भवितुं नार्हति। अतः वचन सामर्थ्यात् अधिशब्देन अधिकरणस्य उक्तत्वेपि तत्र ङी विभक्तेः प्रयोगः भवति। इदानीं विभक्त्यर्थे विद्यमानम् अव्ययम् अधि इति तस्य अव्ययस्य समर्थेन हरि ङीति सुबन्तेन समासः वक्तुं शक्यते। एवं प्राचीनाः कल्पनां कुर्वन्ति। नव्याः वदन्ति भो आवश्यकता एव नास्ति। अयं दोषः कदा आगतः? यदा उदाहरणं भवता अङ्गीक्रियते, निपातेनापि अभिधानम् अङ्गीक्रियते। अस्माभिः प्रोच्यते अभिधानं केवलं चतुर्भिः अङ्गीक्रियते, तिङा कृता तद्धितेन समासेन। अत्र अधिकरणस्य अभिधानम् अस्ति किन्तु तिङा अभिधानं नास्ति, कृता अभिधानं नास्ति, तद्धितेन अभिधानं नास्ति, न वा समासेन। अत्र अधिना अभिधानं वर्तते, अधिशब्देन अभिधानं, तेन अभिधानं नाङ्गीक्रियते। अतः अधिशब्देन अधिकरणस्य उक्तत्वेपि अत्र इदानीं किं भवति? सप्तमी स्वतः एव जायते। सप्तमी जायते चेत् वचन सामर्थ्यात् विभक्तिः नैव कल्पनीया इति नव्याः वदन्ति। प्राचां मते निपातेन यदि अभिधानम् अङ्गीक्रियते तदा तु अधिना निपातेन अधिकरणस्य उक्तत्वात् सप्तमी नैव प्राप्ता। अतः सप्तमी संपादनाय वचन सामर्थ्यादिति कल्पनीयम्। नव्यानां मते तावत् केवलं चतुर्भिः अभिधानं, निपातेन अभिधानमेव नास्ति,
उक्तत्वमेव नाङ्गीक्रियते। अतः अधिशब्देन अधिकरणस्य उक्तत्वेपि तत्र सप्तमी भवितुमर्हति स्वतः। एतावता वचन सामर्थ्यात् सप्तमी इति कल्पना नव्यानां मते नैव करणीया। तदेव वक्ति अत्र बहु सम्यक् सभापति सर्वोपाध्यायेन विवेचितं वर्तते। तदेव अग्रे वदति, पश्यतु, किंच अधिहरि इत्यादौ प्रत्यासत्या विभक्त्यर्थे अव्ययम् तद विभक्त्यन्ते नैव समास विधानात् तत्र अधिशब्देन आधारत्वस्य उक्ततया सप्तमी अप्राप्तया वचन सामर्थ्यात् सप्तमी इत्यपि न कल्पनीयम्। निपातेन अभिधानेपि विभक्ति स्वीकारे बाधका भावात्। यथा भीष्मं कटं कुरु इत्यत्र द्वितीयया सुविभक्त्या कर्मणः अभिधानेपि भीष्मम् इत्यत्र द्वितीया जायते। यथा चतुर्भिरेव अभिधानं तद्वदेव इदानीम् अधिशब्देन अधिकरणस्य अभिधानेपि तत्र सप्तमी स्तुत्राम जायते। एतावता वचन सामर्थ्यात् सप्तमी कल्पना कृता प्राचीनैः। सा कल्पना इदानीं नैव करणीया इति नव्या वदन्ति। वचन सामर्थ्यात् सप्तमी इत्यपि न कल्पनीयम्। निपातेन विधानेपि विभक्ति स्वीकारे बाधका भावात्। अतएव अभ्र आंग अपः इत्यत्र आंग इति निपातेन अधिकरणस्य उक्तत्वेपि अभ्र शब्दात् सप्तमी सिद्ध्यति इत्याहुः। अतएव एकं वाक्यमस्ति, अभ्र आंग अपः। अत्र पश्यतु, आंग इति अधिकरणे वर्तते, अथापि अभ्र इत्यत्र सप्तमी। कथं? यदि निपातेनापि अभिधानम् अंगीक्रियते तदा आंग इति निपातेनैव अधिकरणस्य उक्तत्वात् अभ्र इत्यत्र सप्तमी विभक्तिर्न स्यात्। किन्तु तत्र न केवलम् उदाहरणमात्रम् अपितु परिगणनमिदम् एतावता तिनाभिधानं कृताभिधानं तद्धितेन अभिधानम् अथ च समासेन अभिधानम् अंगीक्रियते। तत्र अस्माभिः अन्येन सुविभक्त्या निपातेन वा अभिधानं नास्ति। अतएव आंग इति निपातेन अधिकरणस्य उक्तत्वेपि अभ्र इत्यत्र सप्तमी भवति। अभ्र आंग अपः इत्यत्र सप्तमी जायते। तत्र सप्तमी सर्वेषाम् इष्टा वर्तते। एतावता प्राचीनैः निपातेन यद अभिधानम् अंगीकृतं तत्सर्वं भाष्यविरुद्धं युक्तिविरुद्धं च भाति। अस्तु, अद्य सोमवासर आसीत्, बहु व्यस्तता आसीत्, अथापि अत्र अहं संस्कृत गंगायाम् इदानीं पाठयन् अस्मि। तत्र प्रातः कालादारभ्य किंचित् किंचित् अत्र चलति। पुनः अत्र श्वः आगत्य अहम् अत्रैव पुनरपि इमं पाठम् अग्रे सारयामि। अस्तु, अद्य तावदेव। यतोहि यत्र संस्कृत दिवसः आसीत्, भवद्भिः साकम् अवश्यं मेलनीयम् इति कृत्वा अहम् आगतः। अस्तु, जयतु भारतम्, जयतु संस्कृतम्।